विवादश्चामृतं दिवि विवादपूर्ध्वमुदय पुरुषः पादो स्नेहाभवात्परः ततो विष्णुं चक्रावत् शासनानशने अभि तस्माद् विराडजायत विराजो वादिपुरुषः स जातो हच्चरितः पश्चाद्विभूमि मधोपुरः यत्पुरुषेण अभिषा देवाशिज्ञामलन्वतः वसन्तो अस्य श्रीधाज्यं ग्रीष्महित्मश्चरद्दतिः सप्तास्यासन् परिधयः त्रिसप्तशमिदाङ्कुतः देवादशिज्ञं तन्वारः अभग्नं पुरुषं वशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः येन देवा अयजन्त साध्याभिचयच्चये यत्तूतं यच्चभव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराघातो शुद्धो देवो एको नारायणः तद्वितीयो अवसि गच्छितन् एवं वेद एतत्तदर्वणः शिरो योधीते ओमित्यग्रे वायुधरेते नम इति पश्चात् नारायणोत्परिदिष्टात् ओमित्यग्रे एकाक्षरं नम इति द्वि अक्षरे नारायणिति पञ्चाक्षराणि यो ह वै नारायण स्वस्ताक्षरपदमध्यन्ते अनुपब्रुवः सर्वमायुरेति विञ्जते प्रजापत्यं गायस्